अस्मिन् कलशे महाकालीं ध्यायामि आवाहयामि स्थापयामि पूजयामि अक्षस्रकलशं गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डौ शक्तिमसिन्तु जलमजलजं घण्टां सुराभाजनो शूलो वासुदर्शने दधते हस्ते प्रसन्नाननां सेवे शैरिभवर्तिनीमिह महालक्ष्मीं सरोजस्थिताम् अस्मिन् कलशे महालक्ष्मीं ध्यायामि येषु कलशेषु महालक्ष्मीं आवाहयामि स्थापयामि पूजयामि घण्टा शूलहलानि शङ्खमुसले चक्रं धनुस्सायिको हस्ताब्जे धरितिं घनान्तरसच्छीदां सुतुल्यप्रभा गौरी देहसमुद्भवान्तरिगदामाधारभूतां महा पूर्वामत्र सरस्वती मनुमजे शुम्भादिदैत्यान्तिनीं येषु कलशेषु महासरस्वतीं ध्यायामि आवाहयामि स्थापयामि पूजयामि जातवेदसे सुनवाम सोमवराति यतो निदहाति वेदः सनः परशति दुर्गाणि विश्वानावे वसुन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफले सुदुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पोश्च पृथ्वी बहुलान पूर्वे भवातोकायतनया यशयोः विश्वानिनो दुर्गः जातवेदस्सिन्धुन्दनावादृतादिपर्षि अग्ने त्रिवन्मनसा गृणानोऽस्माकं बोध्यपिता तनूनां पृतनाजितगुं सहमानमुग्रमग्निगो हवेम परमासधस्तात् स नः परशतति दुर्गाणि विश्वाक्षामद्देवोति दुरितात्यग्निः प्रत्नोषिकमीड्योध्वरे शनाच्चहोतानव्यचसत्सि स्वाञ्चाग्ने तनुमं विप्रयस्वास्मभ्यं च सौभगमायजुस्व गोभिर्जुष्टमयिजोनिषिक्तन्दवेन्द्रविष्णोरुणसञ्चरेम नाकस्य प्रश्नभिसंवसानो वैष्णवीन् लोकयहमादयन्तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् येषु कलशेषु महादुर्गां ध्यायामि स्वरूपिणीं चण्डिका परमेश्वरीं ध्यायामि आवाहयामि स्थापयामि पूजयामि